दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयात् तथा परित्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरादृताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं तद्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युता वारभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलौ षडाश्रयेरुन्नयत्यजसु शुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करनैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोत्थमहरालये यदा शेषवक्त्रदहनोष्मनार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतिः तद्ददात्मककतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् व्यक्ताव्यक्तमिदन्न किञ्चित् भवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्ध विकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिस्तत्रैकस्त्वमशिष्यथाः किल परन्नन्दा प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोच्च मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम्
माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संज्योतिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्तैजसतामसाविति भवन्नादेन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वार्तार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं च तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसंशात् पुनस्तन्मात्रन् नभसो मरुत्पुरपते शब्दो जनित्वत्बलात् शब्दात् व्योमततः ससर्जित विभो स्पर्शन्ततो मारुतं तस्मात् रूपमतो महोत्थ च रसन्तोऽयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथङ् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्या विशंश्चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यथाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराटाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वामयात् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलो वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फत्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमध्वोऽसु तलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिर्वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालौ शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निर्बद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचनाट च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलन्तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्राम्
माया विलास हसितं श्वसितं समीरो जिह्वा जलौ वचनमीश शकुन्त पंक्तिः सिद्धादयस्वर गणामुखरन्ध्रमग्निर्देवा भुजास्तनयुगन्तव धर्मदेवः पृष्ठन्त्वधर्म इह देव मनस्सुधांशुरव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः क्षोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्टसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनो वदनाब्जबाहु चारूरुयुग्मचरणं करुमा करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमां जीयादिदं वपुरनिर्वचनीयमीशा ईदृज्जगन्मयवपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनस्तस्यो ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यंशं सन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूद्भीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्त हृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ता कुलस्तस्थिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु दीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोक क्रोध विमोह साध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्द झरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा तत्पिशः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनास्तत्ते धाम निरस्त सर्वमशलं वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे तत्रैव प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृतिः श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणङ्कारणं विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशामावृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषतं मम विभो ज्ञानं तदा पादयत्
द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि समं स्वसृष्टैर्नैमित्तिकप्रलयमा पुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्या सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमासितदा विसृष्टिः पञ्चाशदब्दमधुना स्वभयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुस्तदेदमेकार्णवमास विश्वं तवैव वेषे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजे न तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिं प्रथमप्रबुद्धा प्राबोधये त्वामखिल विश्वनाथ विबुध्य च त्वं जलगर्भशायीन् विलोक्य लोकानखिलान् प्रलीलान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदा द्रष्टिं ततस्त्वदीया दयिनाभिरन्ध्रादुदं चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूप मुकुलायमानं तदेतदम्भोरुहकुङ्मलं ते कलेबरात्तोयपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वाधामभिर्ध्वा तमलं न्यकृन्तत सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो स्थितस्व कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदृशं विवृत्ताननश्चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम्
महानवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्त्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्वकृतनिश्चयः स खलु नारदन्ध्राध्वना स योगबलविद्यया समवरूढवान् प्रौढधी स्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रियस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधवशदीकृतस्त खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यत्यष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकटोल्लसत् कटकहारकेयूययुं मणिस्फुरति मेखलौ सुरविवीत पीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत् कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठामिति द्रुहिण वर्णितः स्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादधामुदित चेतसं वेदसम् शतं कृततपास्ततस्त खलु दिव्य संवत्सरान् अवाप्य च तपो बलं मतिबलं च पूर्वाधिकम् उदीक्ष किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः वैकुण्ठवर्धित बलूथ भवत्प्रसादात् अम्भोजयोनिसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चान् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्यागृहास्मि मतिरा कविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधौ ससृष्ट्वा उदामता सपदार्थ विधान दोनस्तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकौ सनन्दं भूय सनातनुमनि च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानस्त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्गः सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजा सृज तपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भुवदीरितात्मा तस्यातसर्गरसिकस्य मरीचिरत्रिस्तत्राङ्घ्रिरः कुतुमुनः पुलयः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः
धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणी विधाय विधिरङ्क च सङ्कुलोऽभूत् त्वद्बोधितैः सकनदक्षमुखैस्तनूचैरुद्बोधितश्च विरराम तमो विमुच्यन् वेदान् पुराणि वहानपि सर्वविद्याः कुर्वन् निजानगणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पादाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् सनकादयस्ते मुनीश्वराः पुरतीतकक्ष्याः भवद्विदृक्षून् स्वास्थौ जयस्तान् विजयोऽप्यसन्धा तेषां च समाप्तोपः वैकुण्ठलोकान् कष्टौ युवान् दैत्यगतिं भजन्तम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्ति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुरानन्दयस्तानभिराममूर्त्या प्रसाद्यगीर्भिस्तुवतो मुनीन्द्रानन्यनाथावत पार्षतौ तौ प्रसाद्यगीर्भिस्तुवतो मुनीन्द्रानन्यनाथावत पार्षदौ तौ सौरभयोगेन भवैस्त्रिभिर्मामुपेति मिथ्याप्तकृपण्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ द्वितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषा निरुन्धानि च वासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मौ सलिले निमज्य चचार गर्वादिनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नाम् सृष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानौ सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभोरम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् दद्यापि मज्जति महि किमहं करोमि इत्थं त्वदङ्घ्रियुगलौ शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द अंगुष्टमात्र वपुरुत्पतितः पुरस्तात् भूयोत कुम्भि सदृशः समजृम्भतास्त्वम् अग्रे तदाविदमुदीक्ष्य भवन्तमुच्चैर्विस्मेरतां वितिरगात् सहसूनुभिः स्वैः कोशावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेज्जितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः
सद्यो भवन् किल जघर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुमुर्भवन्तम् तत्स्तोत्रहर्षुलवनाः परिनद्य भूयस्तोयाशयम् विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवान्मुखघोरघोनः चूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रन्मुनीन् शिशिरयन् नवतीरिता त्वम् अन्तर्जलन् तदनु शङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्निमालम् आविश्य भीषणरवेन रसातलात् आकम्पयन् वसुमतिमघवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिकेटान् दंष्ट्रान् पुरेण वसुधा मदधाः सलीलम् अभ्युद्धरन्नतधरान् दशनाग्रलग्न मुस्तान् पुराङ्कितैभाधि कपीवरात्मा उद्धूत घोर सलिला जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् हिरण्याक्षं तावद्वरद भवदन्वेषण परम् चरन्तं सांवर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् दनुजमपि निन्दंस्तव बलम् समायावि विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथो भवन्तं सम्प्रापद्धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तन्दिति सुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुन्था मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुम् निरुन्ध्याः सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवो गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदंस्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवन्पातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्रन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातः प्रमथितो गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदया मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा गृहाजिह्वायन्ते परपुरुषकर्णे च चमसाः
विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी स्मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयिता न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् सत्पुनस्त्वदुपासन प्रभावादयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द वनमेयुषि कर्दमे प्रसन्ने मत्त सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदौघात् मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगत गुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्ते साहि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः
कपिलतनुरिति त्वं देवहूत्यै युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मोह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तु दत्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं वृत्तनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परम किमु बहुत्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम् दक्षो विरिञ्चो तनयोद्धमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितुषुष्वदां च स्वाहौ हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणे शुशुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदितः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवस्सुरौघाः सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द दैत्यों सहस्र कवचं कवचैः परितं सहस्रवत्सर तपस्समराभिलव्यैः पर्याय निर्मित तपस्समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतौ सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातुमान् भदरिकाश्रममध्यवात्सीः शक्रोत्थते शमतपोबलनिस्सहात्मा दिव्यान् गणा परिवृतं प्रजिघायमारं कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्ष विशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीत्यस्य त्वाया जगदे मृदुहासभाजा भीत्या लमङ्कज वसन्त सुरः गणावो मन्मानसन्त्विह जुषद्वमतिब्रुवानः तौ विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारककातराक्षीः सन्मोहनाय मिलिता मदनादयस्ते त्वत्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जुगुर्हुस्त्रपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशी तव कथान् च निशम्य शक्रः पर्याकुलो जनि भवन्महिमावमर्षात् एवं प्रशान्तरमणीयतरावतार त्वत्तोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु दातुरतिलालनया रजोन्धो नात्यादृतस्त्वयि त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धः स भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां यमानीत् क्रुद्धेशमर्दितमकः स तु कृत्तशीर्षो देवप्रसादितः हराधतलब्धजीवः
त्वत्पूरितक्रतुवरः पुनरापशान्तिं स्वत्वं प्रशान्तिकर पाहि मरुत्पुरेश उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गता भूः अङ्गे पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरान् सुरुच्या दुःसन्त्यजा खलु भवद्विमुखरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरन् दुरुक्तिनिहतः स गतो निजाभाम् सापि स्वकर्म गतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणौ शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छवसिते दिगन्ते देवार्थितस्तव मुदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तादाविर्बभूविथ विभू गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तम् दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्टूष्मानमवगम्य कपोलदेशे संसृष्ट वानसिदरेण तथा दरेण तावद्विबोध विमलं प्रणुवन्तमेन मा भाषतास्तवमवगम्य तदीयभावम् राजन् चिरं समनुभूय भजस्व भूयः सर्वोत्तरन् ध्रुवपदं विनिवृत्तिहीनम् इत्युचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेन् देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनदादुपेता त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समन् ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायणाखिल गुरु भगवन् नमस्ते जातस्य ध्रुवकुल एव तुङ्गकीर्तेरङ्गस्य व्यजनी सुतस्य वेन नामा तत्तोष व्यथितमतिः स राजवर्यस्त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्यरूपनिहितः
कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यरोत्सीत सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्कश्चनेति त्वद्निन्दावचन परो मुनीश्वरैस्तैः शापाग्नौ शलभद क्षामनायवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे दोर्दण्डे परिमथिते त्वमाविरासीः विख्यात पृथुरिति तापसोपदृष्टैः सूताद्यैः परिणुत भाविभूरिवीर्यः वीणात्या कबलित सम्पदद्धरित्रीम् आक्रान्ता निज धनुषा समामकाशीः भूयस्तान् निज कुल मुख्य वत्सयुक्तैः देवाद्य समुचित चारु भाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दौ सुरभितनूमदोदुहस्त्वम् आत्माने यजति मखैस्त्वयि त्रिधामन् आरब्धे शततम वाजिमेधयागे स्पर्धालुष शतमख एत्य नीच वेशो कृत्वा स्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनौ हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् मधुरिपुमैक्षथा स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्थं मुनिनिवहो हितानि संसन् ऐक्षिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानो सनकमुखोऽति तद्दधानः स्वात्मानो स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगोघं प्रशमै वातगेहवासिन् पृथोस्तु नक्ता पृथुधर्मकर्मठः प्राचीन बर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसस्सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरतादशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीजलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसानिरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरदञ्चु तद्युतिः प्रचेतसान्तावदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां कयारमध्वन् दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेतिन्यगदो मुदैवतान्
ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम्। नमः पार्वतीपतये हर हर महादेव। प्रियव्रतस्य प्रियपुत्रभूतादाग्निधराजा दुरितो हि नाभिः त्वां दृष्ट्वा निष्टतनिष्टमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यः सुतमध्यमानः स्वयं च निःशेहमिति स्पृहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूषभाभिधानः अलोकसामान्यगुणप्रभाविता शेषजनप्रमोदः बोलो श्री ऋषभदेव भगवान की जय। त्वयि त्रिलोकी पृथिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्युषेणी ततः किलानन्दपदं पदन्ति इन्द्रस्त्वदुत्कर्ष कृतादमर्षाद्वर्षनास्मिन् जना भवर्षि यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद्व्यदधासु वर्षम् जितेन्द्र दत्तान् कमनीं जयन्ती मथो त्वहन्नात्मरताक्षयोक्ति अजीजनस्तत्र शतन्तनुजा येषां क्षितिशो भरतोऽग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्य पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयूव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपम् गवाहृताङ्गः पुटकाचलित्वं तापान् मम पाकुरु वातनाथ सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् श्रीकृष्णार्पणमस्तु। Hari Om everyone. Thank you for joining and thank you for giving us such an awesome chanting. Each one of you has taken such lovely effort and it's good to see all of you with such auspicious environment that has been created. Amazing. Each one of you were amazing. Now what we have to work on is the speed. So we've taken good 20 minutes extra. So from beginning, the speed should be there. Somewhere when Anita started, the speed was, taken. So first, even Sahana started good, but then that speed dipped. Even somewhere between around 13, 14, around there, the speed had dipped. So we should go so that these 20 minutes should also fit in 1 hour. So excellent altars, excellent atmosphere. And not many of you have made any grave mistakes. So that's the best part, that all of you have
taken efforts to fit in your pronunciation. So, of course, the first priority is pronunciations, which of course you all have taken good efforts. So it's so nice to see that. Amazing. Great going. So when we will do our next Parayan, we'll keep this in mind, that the speed. So now pronunciation part is more or less good, and we'll probably follow the same thing. Each one prepare your Dashakam beforehand, and that would give good, excellent, well done. So let's join for the daily Gita. We'll complete next 5. We'll have one more Parayan from 1 to 25. Then at 30 also we have. So this much time we can take for 1 to 25. But for 1 to 20, within 1 hour should happen. So 15 minutes this time. Thank you. I hope you all also enjoyed. Hari Om. Hari Om. Thank you, Varshaji. Thank you. Thank you. Thank you, Dr. Thank you. Thank you. Beautiful Thank chanting. Thank you so much. Beautiful chanting by everyone. Enjoyed a lot. Thank you. Thanks for this opportunity, Varsha. Thank you so Thank you much. again. Lovely. And see, within a short while, Narlu can Purahan altar Bhari Chamjala. Very beautiful altar. Very good. We should take efforts actually to decorate our altar. I said at least minimum 1 lamp and 1 Krishna. But when you go beyond that to put even an agarbatti and flowers and fruits and all, it's that atmosphere. What atmosphere you create, that's the feel and elevation that you would be getting. And I'm sorry for 3 chanters. The recording was not there. My Zoom got stuck and frozen. I had no access to any buttons to do anything that time. So I'm so sorry, but we will have one more round with good speed. Hari Om. Let's join the daily Gita now. Hari Om. Thank you, Hari Om. Varshaji. It was such a lovely Thank you experience. very much, Guruji, for wonderful teaching. Namaste ji. Yes, that's thank you. Thank you, Guruji. Thank you. Hari Om. Hari. Indraji, amazing. Well done. Thank you. Thank you, Ji. It was a learning experience for me. Good. Well done. Well done. Thank you, Ji. Hari Om. Thank you. Hari Om.